श्रीमारुतिस्तवः श्रीमतरामाय नमः। एतत्स्तवीयपचैकपादप्रथमाक्षरैरुचार्यमाना रामरक्षास्तोत्रीयायैते श्लोकाः। शिरो मे राघवः पातु बालं दशरथात्मजः, कौशल्येयो दृशौ पातु विश्वामित्रप्रियः श्रुति, ज्ञानं पातु मकत्रातां मुखं सौमित्रिवत्सलः, जिह्नां विद्यानिधिः पातु कण्ठं भरतवन्दितः, स्कन्दौ दिव्यायुधः पातु भुजौ भग्रेश कार्मुकः, करौ सीतापतिः पातु हृदयं जामदग्रिज्यत्, मध्यं पातु करध्वंसी नाभिं जाम्बवदाश्रयः, सुग्रीवेशः कटी पातु शक्तिनी हनुमत्प्रभुः, ऊरु रघुत्तमः पातु रक्षकुलविनाशकृत्, जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः, पादौ विभीषणश्रीदः पातु रामोऽखिलं वपुः, इति शं श्रीः। अथ श्रीमारुतिस्तवः। श्रीगणेशाय नमः। मङ्गलाचरणं राजते जौपमे विराजते यासने महति राजतेऽत्र सा, सर्वदानव खदग्रि सर्वदा सर्वदा दतिमती मतीनतात्, सहंसका हंसगति प्रवीणा वीणामुपादाय निजां स्वपाणौ, सरस्वती सा मम चित्तरङ्गेरं गेयमारभ्य नटीव नृत्यात्, माधवनन्दन नित्यानन्दनतो नन्दनन्दनो नान्दात्, स्वपादारविन्द नन्दितामिन्दी इन्दिरम् इन्दिरेशः, चानन्द्यात्। अथ स्तव प्रारम्भः। सिज्ञानमञ्जमुकुटैः सुकुटैरिवोच्चै, रोचिर्भिरद्भिरिव रुद्वतरान्तरालैः, मेद्यैः सुरैः पदयुगं बहु सिच्यमानं, रामानुगस्य विनुमो द्युतत रूपमानं, धर्मोपमान भवतापजुष पुमांसो वः सत्यमेव सुखदः परिदर्श्यते वः, पादद्युपादप उदेति वनौकसोतिर्तुच्छाय एष इति तत्तलमाश्रयध्वं, बायन्नकेभ्य उदिता मुदिता समुद्र लङ्घस्य साधु समये समयादधस्तात्, दर्वीकरेभ्य इव सूचयितुं प्रियं स्वं शर्म प्रयच्छतु कपीश पदद्वयं तत्, रक्ताः यत्र वृषमङ्गलं यो रमन्ते, तात्सारितेव रुचिराश्रयं यं मत्वा परं व्रजति रक्ततरापि सस्वौ, संयुतो हनुमतो नु मतोऽङ्घ्रिपद्मः, कौधावते तिगमिताम्बुदये तु यस्मै, शल्यादिभिर्विरहतां सहितां प्रकाशैः, येयामिव स्फुटयितं पदवीं यदीया, योज्येव याति पदरुक् पुरतः स पातु, दृष्टा यदीयपदपङ्कजमेकवारं, शौटीरवीर्यसहितं जलराशिलङ्के, पापात् प्रमुच्यते इहैव नरश्च पूज्यो, तुल्यो भवत्यवतु सोऽनिलनन्दनो नः, वित्यज्य याति जनकस्य गृहं हि जाता, श्वासारतां सुदधति स्वविरुद्धिकाले, मिथ्यात्वहीनमिति निर्दिशतीव यद्भास्तेन वेश्म भजते भजते पदे ह्यत्, प्रिय सर्वदैव बहु रक्ततराङ्गुलीश, यः श्रीमतो हनुमतोऽङ्घ्रियुगप्रकाशः, श्रुत्यादिकीर्तितगुणो दशदिक्षु सूर्यो, तीन्देयमित्यवगतः कविभिः सभोग्यात्, द्रातव्यभव्यसुरभिः सुरभिः सदा प्रणन्दन् मनोभिर्मरैर्भ्रमरैरिवोच्चैः, पापप्रताप सुसमापनतापरहसो तुल्यः पुनातु पुरु पावनि पादपद्मः, मय्युच्छ्रितात्मनि कयेदत आयितीव, कज्योतिषां समुदयाय ऋषेव रक्ता, त्रासं प्रदातुमितये हि यत् प्रभोर्त्वं, तार्यात्स देव भवतोऽङ्घ्रिपद्मः, इति पादवर्णनं समाप्तं, मुञ्चन्फनामजगरोति गिरोयमित्थं कं संस्पृशन्नुरुपरितः परितश्च यस्य, सौलभ्यतः परिचितः कविभिः सुपुच्छो, मिथ्यात्वमन्तयतु नः सह समीरसूनुः, त्रियं स्वपुच्छमलमच्चकशाशुपट्ट वत्सन्ततं ह्युपरितः परितः प्रकम्प्य,
संताडिता हनुमता रिपवः सदूते लह कंपयेत किमुना स्म दरातिवर्गं जित्वा चमुच्चलितमन्यपरं प्रतीवा राम कर्तुमीहितवतः समदं समानं विर्वालधीरयत येदिव कं हि यस्यादास्मान् प्रबोधयतु सोऽप्रथमो व नौकाः निन्येयमाशु शमितां शमितस्वभक्ता दः शान्त एव हि हरिस्मरणे हनुमान् पापि द्विषां च शमने स्वयमद्भुतः स्वतुल्यं यदाच्चमिह गुच्छय तात्सपुच्छः दर्पदलनं गलनन्दिताहिं तं दद्युषोऽवतु कपेः स्तिमितः स पृच्छः भव्यो भवत्तदनु यस्य हि बालहस्तो रक्षोदयानुगतियन्त्रित सूत्रशाली तन्यातमामतिमतिं विहितस्तुतीनां बन्धस्य तद्वनुमतो ललितं सुलूमं दिष्टा हि बन्धनमवरिव्रजमाशु येने तः पृच्छतोऽपि फणिनेव बबन्धवीरः स्कन्दाभयीशजतया सशक्तितायां दौरेयतां कपिपले ददते तदां सह दिष्ट्या तु यस्य भव कूपनिमग्रजन्तून् व्यामोहितानुपरिकर्षति पुच्छरञ्जुः युद्धे हि येन करटीव करेण वीरो दः पातयन् विटपिनो न हि विघ्नमाप पापं लुनातु मलमल्लकिनः सुमल्ल तुल्यस्य लूमममलं ममलम्बितं तत् भुञ्जीत तत्फलमिहैव स यो यदज्यात् जोर्त्यप्रदं परह्रदो निदिशन्नितीव भव्यो हि भूरिषु तमैक्षयताद्विमप्याग्रे पूर्वमात्मनि स पातु कपीशपृच्छः शक्तो निशाचरमः स्थिलीकृतौ यः कार्ये वशीकरण आशु च शूर एव मुञ्चेद्वशे स्थितमरिं सुखशैव शोभौ कः पातु शौर्यमनिशं बहु स पुच्छः इति पुच्छवर्णनं समाप्तं कण्ठोत्तमाङ्गलसितौ सुसिता विवाहि रौप्याविव स्वतनुजाय हरेण दत्तौ सीदद्विरे वमरिभिः प्रवितर्कितौ यौ तावत्रशं वितनुतां कपिराजबाहु पद्मेशनाम कथकान् प्रति प्रदत्तो तिः श्रीशदूत उदितं यमदूतमन्ते प्रात्यं प्रपात्य मिषतोनु ययोर्ददे तत् तुच्छस्य मुद्गरयुगं भज तद्भजौ तौ ह्यत्याङ्गतोरि सुदृशां मृतभर्तृकाणां दस्योः पृतोः स्वसहसा सहसा च हत्या यन्त्रेण योऽङ्गदमणेर्भुजयोश्च तत्राजानान्नुतार्थचयमाशु विभुः सपायात् मह्युद्भवार्पितमणिग्रहणच्छनेनुदग्राननस्य सुकपेर्नमितो भुजो यः न्यस्य स्वकेः समतां नतपानिकोश जिता सन्मणि फनमणि मनुते स्तुवेतं मत्वा गिरिं तृणमिवोद्धृतवान् कपीशो यङ्गहि यस्य सहसा स हरीशबाहु पापैर्निशाचर चयैस्रपयैव दुष्टो तुल्यः शुचं शमयता मयतां च शोभां कद्योतमुद्गतमवेत्य रसालमेव रत्यातमात्मुमित उत्पततोतिवातेः द्वञ्चद्रुणिर्भुजयुगल्य दिरोहिणीया सीदन् नृणां दिवि गमाय तथा श्रयेतां नाभस्वतस्य च सदर्पकचेष्टितं तद् बिन्दानमर्तिगणमुज्ज्वल चारुशोभं जाग्रत्पलाशपतनं मधुमाधवीया मह्नीं श्रियं तुलयदुच्युतदोर्दयं वः वह्नेषितुर्भुजलताङ्गुलि शाकिकाख्यादासक्तपाणिदलकङ्कणिका च यत्र श्रुद्धेयमृत्पृतुधरस्फुटितं सुमं तद् यः सार्थकः करद्रुतः खलु मुद्गरोऽस्ति सष्टुस्मराम्यपि च तौ सुकपिप्रवेष्टौ ग्रीवासु कम्बुमतिनाभिजल ब्रह्माड्ये वेलोत्कटे हनुमतोङ्गदौ च यौ सा शः सत्कविः सुमनते तटभित्तिबन्धौ कञ्जासनेन रचिता रिपुताडनाय डीकुयाविमो हनुमतः किमु दीर्घदण्डौ पास्तम्भको हरिरदादु तद्धर्तु मर्या तुन्नं जगन्मिति मतौ नमवाति बाहु इति भुजवर्णनं समाप्तं सक्तद्युतेर्द्युतिविभात विभातकालोत्
तिथ्याच्च कक्षविधृतो रविमण्डलस्य नीकाशभावमयमानमतासमानं हर्यच्च बल्लपतिमन्त्रिमुखं तदव्यात् नृत्यो रविः किमुदितो न तु पूर्वसानु मत्कूट एष किमु राजति पूर्णचन्द्रः प्रत्यक्षमेतदह रामनितं तु यस्या बहु सम्मुदा जनकजाप्ति जयान्तराणि ऊरु प्रदाटयत एव हि तस्य वाते रूढप्रसादमवलोक्यत आननब्जां रत्येते सम्प्रतितरुक्षमुखैः सदा स दूतकृन्निषाटगणमेजयतां मुखेन्दुः तत्यं भवेद जलदो यदि पद्म उच्चत् महः सर्वदापि च स तापनमण्डलेन पादोत्करेण न हि जात्वपि तापितः स्यात् तुल्यत्वमात्मनि तदेव लभेत येन रत्या यदुः सुखबिभत्सु निबन्धदत्ता चः किं कथञ्चन हठात्तपदप्रयोक्ता कुञ्चन् भ्रुवो विरचने कविवर्यमानि लब्धुं कवीश्वरपदं प्रभवेन् मनुष्यः विज्ञाय हेतुतयितो तुलतां तु तस्य नामूदृशो गुणगणं हनुमन्मुखस्य शक्रोमि वर्णयितुमर्णव पूर्णतानु कृत पार्थवं तु विरमामि नमामि यद्धा जातं यतो जनकजादिगमोत्तरं च नृद्वानि गर्जित मुदूर्जित मार्जवाड्यं नीत्वा स्वकर्णपथमद्वितटे भटेन्द्राः स्नेहुर्न कर्णयितुमर्णवपूर्णगीर्णं तुष्टा वितर्क्यशिखिनो धनगर्जितं यत् कृतसाश्च नैजललनाललनाविलोलाः पातोदिमात् पवत आप्तविदेहजस्य तुष्टिं हनुमतैवात नितुव्यनृत्यन् जन्तुर्व्रजोऽपि वनजो यतभक्तसक्ता देहं हि यत्सपदि केसरीनन्दनस्य दक्षं निशम्य मनसा विहितेन चित्रं शर्म प्रकर्षमतुलं लभते सलीलं मुखस्य मर्कटकुले बतयातु दानान् काड्यं सुनीतवत आशुगजस्य यच्च तथ्यं व्यबुध्यत तदा जयतोपशब्दं कः सत्कविनिर्ह्य कपीन्द्रमुखं तदव्यात् इति मुखवर्णनं समाप्तं पादेन योरिशिरसि प्रहर्ति विधाय दौख्यप्रदां स्वचरणस्य च शोनिमानं विज्ञो न्यदर्शयत रक्तमिषेण नूनं श्रीबीनाशकः कपिवरोऽस्तु समे प्रसन्नः षट्पद्भिरीश्वर पदाम्बुजयोर्युगः प्रणत्य स्थितोरिलति चाशु गजश्च नागैः श्रीमन्मुगार्यभिरु केसरीपुत्र इत्यादः सम्प्रदार्य जगृहे स्वत एव मेभिः पातात् स पावनिरपावन पापपातात् तुन्नस्वकानिह भवे परिदिन्वि तुन्नः रागात् राम इति चाक्षजयी निराग मोक्षप्रदोऽप्यभिहितस्व सुभक्तमोक्षः किन्नत्वमाप्यरुदितेन च योऽस्रपत्वं लङ्कौकसामृतमसादय दाञ्जनेयः वन्दः स्वैक्षत शिवोद्भवतां यया च सापुः क्षेममात्मसुखदः स करोतु भद्रम् इति श्रीहनुमद्वर्णनं समाप्तम् आद्याक्षरप्रकटितोत्तमरामरक्षा स्तोत्रीयपद्ममणिनाप्युतुम्नास्तवेन रक्षा भवत्युभयतस्त्विति गेय इत्यो अष्टस्तैष पठनीय उचेलिमूर्च्छः दादी च वशम् उदये ह्युदयाय खास योपाश्चिरयिनो द्विजरामवच्चः तस्यात्मजेषु किल पञ्चसु पूर्वजन्म श्रीमाधवोदरतधीरधुरन्धरत्वम् एकामृतरचने विदधत्प्रतिज्ञा शास्त्रार्थ संलपनमादित यः सभासु श्रीगुट्टलाल बुधतर्क गिरेशतारा नाथादिभिर्गुणवरैश्च बहु प्रशस्तः तत्पुत्रयोर्भगवती तिपादादिलालो ज्येष्ठोऽस्ति पण्डितवरः पितृलब्धविद्यः तस्यानुजेन च सुशिष्यवरेण नित्या नन्दाभिधेन बुधपाद सुकिङ्खरेण येषस्तवो रचिमयोत्सव वैजयन्त्यां सम्पूर्णवासरमहागिरिवैजयन्त्यां लोकान् प्रमोदजलधावनुमज्जयन्यां वर्षे त्रिषन्मनकुगे हनुमञ्जयन्त्यां पुरो भागितया हीनाः पुरो भागितया युताः उत्साहयेयुरत्रार्या दयाक्तपातनेन माम् इति श्री
योधपुरस्तदादिमत कासल्योपाख्य धीरधुरीन श्री माधवात्मजाशुकवि पंडित नित्यानंद शास्त्री रचितः श्री मारुतिस्तवः समाप्तं शुभं भवतात्।